श्री भक्तामर श्रोतम। भक्तामर प्रणति मौलिमणि प्रभाणा मुद्योतकं दलित पापतमो वितानं सम्यक् प्रणम्य जिनपादयुगं युगादा बालम्बनं भवजले पतितां जनानां। यः संस्तुतः सकलवाङ्मय तत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रैः जगत्तयचेत्हृदयैरुदारैः तोष्ये किलाहमपि तं प्रथमं जिनेन्द्रं बुद्ध्या विनापि विबुधार्चितपादपीठ तोतुं समुद्यत मतिर्विगततृपोऽहम् बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्यः क इच्छति जनः सहसा ग्रहीतुं वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमः सुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्तकाले पवनो धतनकृचक्रं को वा तरीतुमलमम्बुनिधिं भुजाभ्यां सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवत्तः प्रीत्यात्मवीर्यमभिचार्य मृगी मृगेन्द्रं नाभ्येति किं निजशिशो परिपालनार्थम् अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरी कुरुते बलान्मां यत्कोकिलः किल मधौ मधुरं विरौति तच्चामृचारुकलिका निकरैकहेतु त्वत्संस्तवेन भवसन्तति सन्निबद्धं पापं क्षणाक्षयमुपैति शरीरभाजाम् आक्रान्तलोकमलिनीलमशेषमासु सूर्यासु भिन्नमिव सार्वरमन्धकारं मत्वेति नाथ तव संस्तवनं मयेद् मारभ्यते तनुधियापि तव प्रभावात् चेतो हरिष्यति सतां नलिनीदलेषु मुक्ता फलद्धुतिमुपैति ननूद्बिन्दु आस्तां तवस्तवनमस्तसमस्तदोषं त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणा कुरुते प्रभेव पद्माकरेषु जलजानि विकासभाञ्जी नात्यद्भुतं भुवनभूषणभूतनाथ भूतैर्गुणैर्भुवि भवन्तमभीष्टुवन्ता तुल्या भवन्ति भवितो ननु तेन किं वा भूत्याश्रितं यैः नात्म समं करोति दृष्ट्वा भवन्तमनिमेष विलोकनीयम् नान्यत्र तोषमुपयाति जनस्य चक्षुः पीत्वा पयः शशिकर धुतिदुग्धसिन्धो क्षारं जलं जलनिधेर्षितुं कैक्षेत् ये शान्तिरागरुचिभिः परमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललामभूत् तावन्त एव खलु तेऽप्यणवा पृथिव्यां यत्ते समानमपरं नहि रूपमस्ति वक्तं क्व ते सुरनरो रगनेत्रहारी। निःशेष निर्जित जगत् तृतीयोपमानम्। बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशिकल्पम्। सम्पूर्णमण्डलशशाङ्ककलाकलाप शुभ्रागुणास्त्रिभुवनं तव लङ्घयन्ति। ये संसृतास्त्रिजगदीश्वरनाथमेकं कस्तान्निवारयति सञ्चरितो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर्नीतं मनागपि मनो न विकारिमार्गम्। कल्पान्तिकाल मरुता चलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित्। निर्धूमवर्तिरपवर्जिततैलपूरा कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि। गम्यो न जातु मरुतां चलिताचलानां दीपोपरस्त्वमसि नाथ जगत्प्रकाशः। नास्तं कदाचिदुपयासि न राहुगम्यः स्पष्टीकरोषि सहसा युगपजगन्ति। नाम्भोधरोधर निरुद्ध महाप्रभावा सूर्यातिसायि महिमासि मुनीन्द्रलोके। नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुवदनस्य न वारिदानां। बिभ्राजते तव मुखाब्जमनल्पकान्ति विद्धोत्य जगत्पूर्वशशाङ्कबिम्बम्। किं सर्वरीषु शशिना हि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमस्सु नाथ। निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरै जलभारिनम्रै। ज्ञानं यथा त्वयि विभाति कृताविकासं नैवं तथा हरिहरादिषु नायकेषु। तेजो स्फुरमणिषु याति यथा महत्तम् नैवं तु काचि सकले किरणाकुलेऽपि। मन्ये वरं हरिहरादय एव द्रष्टा दष्टेषु एषु हृदयं त्वयि तोषमेति। किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि। स्त्रीणां सतानि सतसो जनयन्ति पुत्रान् नान्यः सुतं तदुपमं जननी प्रसूता। सर्वादिशो ददति वाणि सहस्ररश्मिं प्राचेव दिग्जनयति स्फुरदंसुजालं। त्वामामनन्ति मुनया परमं पुमांस मादित्यवर्णममलं तमसा पुरस्तात्। त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्यः शिवः शिवपदस्य मुनीन्द्रपन्थः। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्माणमीश्वरमनन्तमनङ्गकेतुं। योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। बोधस्त्वमेव विबुधाचित् बुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात्। धातासि धीरशिवमार्गविधे विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि। तुभ्यं नमस्त्रिभुवनार्थिहराय नाथ। तोभ्यं नमः क्षितितलामलभूषणाय। तोभ्यं नमस्त्रिजगता परमेश्वराय। तोभ्यं नमो जिनभवोदधि शोषणाय। को विस्मयोऽत्र यदि नाम गुणैर्शेषे त्वं संसृतो निर्वकाशतया मुनीश। दोषैरुपात्त विविधाश्रयजात गर्वैः स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि। उच्चैर्शोकतरुसंसृतमुन्मयूख मा भाति रूपममलं भवतो नितान्तम्। स्पष्टोल्लसत्किरणमस्थितमोवितानं बिम्बं रवेर्विपयोधरपार्श्ववर्ती। सिंहासने मणिमयूखशिखाविचित्रे बिभ्राजते तव वपु कनकावदातम्। बिम्बं वियद्विलसदंसुलतावितानं तुङ्गोदयाद्रिशिरसि विसहस्ररश्मे। कुन्दाविदाति चलचामरचारुशोभं बिभ्राजते तव वपु कलधौतिकान्तम्। उद्धच्छिशाङ्कशुचिनिर्झरवारिधार मुच्चैस्तटं सुरगिरेरिव सातिकौम्भम्। छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चैस्ततं स्थगितभानुकरप्रतापम्। मुक्ताफलप्रकरजालबिभ्रद्शोभं प्रख्यापय त्रिजगता परमेश्वरत्वम्। गम्भीरताररवपूरितदिग्विभागस्त्रैलोक्यलोकशुभसङ्गमभूतिदक्षा। सद्धर्मराज जय घोषण घोषकः सन् खेदुन्दुर्भिर्ध्वनति ते यशसा प्रवादी। मन्दारसुन्दरनमेरुसुपारिजात सन्तानकादिकुसुमोत्करवृष्टिरोद्धा। गन्धोदबिन्दुशुभमन्दमरुत्प्रपाता देव्या दिवः पतति ते वचसां ततिर्वा। शुम्भत्प्रभाबलभूरिविभा विभूते लोकत्रये धुतिमतां धुतिमाक्षिपन्ति। प्रोद्धद्दिवाकरनिरन्तरभूरिसङ्ख्या दीप्त्या जयत्यपि निशामपि सौम्य सौम्यां। स्वर्गापवर्गगममार्गविमार्गणेष्ठा सद्धर्मतत्त्वकथनैकपथुष्टिलोक्या। देव्यध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभावपरिणामगुणैर्प्रयोज्य। उन्निद्रहेम नवपङ्कजपुञ्जकान्ति पर्युल्लसन्नखमयूखशिखाभिरामो। पादोपदानि तव यत्र जिनेन्द्र धत्ता पद्वानि तत्र विबुधा परिकल्पयन्ति। एतं यथा तव विभूतिर्भुजिनेन्द्र धर्मोपदेशनविधौ न तथा परस्य। यादृक्प्रभादिनिकृतः प्रहतान्धकारा तादृक्कुतो ग्रहगणस्य विकासिनोऽपि। सचियोतन्मदाविलविलोलकपोलमूल मत् भ्रमद् भ्रमरनाद बिभ्रद् कोपम्। ऐरावताहमिव मोदतमापतन्तं दृष्ट्वा भयं भवति नो भवदाक्षितानां। भिन्नेव कुम्भगलदुज्जलशोणिताक् मुक्ताफलप्रकरभूषितभूमिभाग। बद्धक्रमः क्रमगतं हरिणाधिपोऽपि नाक्राम्रतिक्रमयुगाचलसंसृतं ते। कल्पान्त काले पवनोद्यत वाहि कल्पम्। दावानलं ज्वलितमोज्ज्वलमुस्फुलिङ्गं विश्वं जिघत्सुमिव सम्मुखमापतन्तम्। तन्नाम कीर्तम जलं समयात्यशेषं रत्ते क्षणं समधिकोकिलकण्ठनीलं। क्रोधोदतं फणिनमोत्फणमापतन्तं आक्रामति क्रमयुगेण निरस्तसङ्कस्तन्नाम नागदमनि हृदयस्य पुंसा। बलगतुरङ्गगजगर्जित भीमनाद माजो बलं बलमतामपि भूपतीनाम्। ओद्धद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात्तम इवासु विदामुपैति। कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारितरणातुर्योध भीमे। युद्धे जयं विजित दुर्जय जेय पक्षास्त्वत्पादपङ्कजवना श्रेणो लभन्ते। अम्भो निधोक्षुभितभीषणनक्रचक्र पाठीन पीठभयदौल्वण बाणवाङ्नो। रङ्गत्तरङ्गशिखरस्थितयान पात्रास्त्रासं विहाय भवता स्मरणाद् व्रजन्ति। उद्भूतभीषणजलो दर्वारभोग्ना शोच्यां दशामुपगताश्च्युतजीवितासा। त्वत्पादपङ्कजरजो मृतदिग्धदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपा। आपादकण्ठमुरुशृङ्खलवेष्टिताङ्गा गाणं विहन्निगणकोटिनिगष्टजङ्गा। तन्नाम मन्त्रमनुषं मनुजा स्मरन्तः सद स्वयं विगतबन्धमयामवन्ति। मत्द्वीपेन्द्रमृगराजदवानलाहि सङ्ग्रामवारिधिमहो दरबन्धनोत्थं। तस्यासुनाशमुपयाति भयं वियेव यस्तावकं स्वमिमं मतिमान् धीते। स्तोत्रस्रजं तव जिनेन्द्रगुणैर्निबन्धा भक्त्या मया विविधवर्णविचित्रपुष्पां। धत्ते जनो य इह कण्ठगतामजस्रं तं मानतुङ्गमवसा समुपैति लक्ष्मी। तं मानतुङ्गमवसा समुपैति लक्ष्मी। तं मानतुङ्गमवसा समुपैति लक्ष्मी। इति श्री भक्तांबर स्रोतम। जय जिनेन्द्र। Like, subscribe and share my YouTube channel.